एतेन कारणेन। तो उत्तमम्। अग्रे चलामः। अग्रे अस्ति दीपक शाह जी। दीपक शाह जी नमस्ते। नमस्ते। कथं सन्ति भवन्तः? आप कैसे हैं? सम्यक सम्यक अस्मि। कुत्र निवसन्ति? कहाँ रहते हैं? अहमदाबाद। अहमदाबाद नगरे। कर्णावती नगरम् अपि कर्णावती नगरम्। कर्णावती नगरे भवन्तः वसन्ति। उत्तमम्। दीपकः ज्वलति, दीपकाः ज्वलन्ति। वाक्यानि वदति वा? अस्तु। जी। सः वदति, सः वदति, एषः वदति, कः वदति, एते वदति, एतः वदति, एषः, एषः, ते वदन्ति, ते वदन्ति। उत्तमम्। ते वदन्ति, के वदन्ति, बालकाः वदन्ति, जनः वदति, जनाः वदन्ति, अध्यापकः वदति, अध्यापकाः वदन्ति। उत्तमं। दीपकः वदति, दीपकाः वदन्ति, जयदेवः शृणोति, जयदेवाः शृण्वन्ति। उत्तमं। भवान् बहु सम्यक् प्रकारेण वदति। उत्तमं दीपक जी, उत्तमम्। अत्र अस्ति एका, अधुना एव दृष्टवान् अहं, नूतना कापि। कृपया यदि वीडियो ऑन कुर्वन्ति चेत् सरलता भवति। महोदय, सॉरी, अहं बहुवचनं वाक्यं वदामि चेत् इच्छामि। आशीष जी, अहम् एकवचनं वाक्यं वदामि। जी वदतु आशीष जी। सः पठति, ते पठन्ति, कः पठति, के पठन्ति, एषः पठति, एते पठन्ति, बालकः पठति, बालकाः पठन्ति, सा गायति, एताः ताः गायति, एता नहीं, ताः गायति, गायन्ति। हाँ, ताः गायन्ति। का गायति, काः गायन्ति, एषा गायति, एताः गायन्ति, रमा गायति, रमाः गायन्ति, बालिका गायति, बालिकाः गायन्ति, शिक्षिका गायति, शिक्षिकाः गायन्ति, गायिका गायति, गायिकाः गायन्ति, उत्तमं। जननी गायति, जनन्यः गायन्ति। आशीषः वदति, अत्र छात्राः शृण्वन्ति। आशीषः वारं वारं वदति, छात्राः वारं वारं शृण्वन्ति। उत्तमं, बहुत बहुत उत्तमं। धन्यवाद। उत्तमम् आशीष जी। टीएवी नमस्ते जी। टीएवी नमस्ते जी, वदति वा? नमस्ते। मम नाम वेङ्कटेशमूर्ति अस्ति। भवतः नाम? मम नाम जयदेववीरः अस्ति। अहं देहली प्रदेशे वसामि। मूलरूपेण बेङ्गलूरुनगरे वसामि। राजस्थान प्रदेशस्य झुंझुनू जनपदात् अस्मि। अत्र संस्कृत शिक्षकरूपेण देहली सर्वकारे कार्यं करोमि। संस्कृत भारत्याः केशवपुर विभागस्य संयोजकस्य दायित्वमस्ति। सहैव संस्कृत मातुः सेवार्थं मध्ये मध्ये एवमेव कक्षायां पाठयामि, सहयोगं करोमि। भवन्तः किं कुर्वन्ति? आप क्या करते हैं वेंकटेश जी? अहं प्रैवेट् विद्यालये कार्यं करोमि। जी जी जी। ये क्लास है विभक्ति ना एनाटला बीजा क्लास नगरे वसामि। जी हाँ, उत्तमम। वेंकटेश जी किंचित अवगतवान? कुछ समझे? किंचित अवगतवान? बालकः पठति। उत्तमम। बालकः पठति, बालिका पठति, बालकाः पठन्ति, बालिकाः पठन्ति, के पठति, के पठन्ति, के पठन्ति, कः पठति, के पठन्ति। जी। कः पठति, के पठन्ति, राधा पठति, रमेशः पठति, रमेशाः पठन्ति,
राधाः पठन्ति। अरे बेटा दिन की सोईडी नहीं। उत्तमम टी वेंकटेश जी, उत्तमम उत्तमम। ध्वनि आगच्छति, मध्ये मध्ये न आगच्छति। उत्तमम उत्तमम। नेटवर्क समस्या अस्ति। अस्तु, हाँ, सम्यक् सम्यक् सम्यक्, उत्तमं वेंकटेश जी। अग्रे पृच्छामि। अग्रे अस्ति सुधा.डी। नमस्ते सुधा जी, कथम् नमस्ते महोदय। अस्ति भवती? सम्यक् अस्मि। पूर्ण नाम सुधा डी अर्थात सुधा दुबे। सुधा दुबे जी, कुत्र वसति? बेंगलूर नगरे। अस्तु, बेंगलूरतः बेंगलूर पर्यन्तं, वेंकटेशतः सुधा पर्यन्तम्। उत्तमं। वेंकटेश जी अपि बेंगलूरतः एव अस्ति। वाक्यानि वदति वा सुधा जी? सुनी। आम जी, महोदय। वदतु कृपया। बोल। सः पठति, बालकः क्रीडति, बालकाः क्रीडन्ति, जननी पचति, जनन्यः पचन्ति, पाचयन्ति। पचन्ति पचति बहुवचने महोदय? पचति पचन्ति पचन्ति, जनन्यः पचन्ति। पाचयति भवति कदा भवति? यथा भवती पृष्ठे तिष्ठति, भवती पृष्ठे तिष्ठति और मां वदति अधुना रोटिका पचतु, शाकं पचतु, पूरिकां पचतु, निर्देशं ददति। तो पाचयति पकवाती है, पचती स्वयं बनाती है अथवा बनाती है। पठति पढ़ता है, पाठयति पढ़ाता है। सम्यक पढ़ाते। हाँ जी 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 सम्यक। जी जी जी। सा वदति, ताः वदन्ति। सा वदति, ताः वदन्ति। काः वदन्ति? सुधा जी, सा वदति, का। हाँ, भवती भूमितले वसति अथवा प्रथमे तले अथवा द्वितीय तले? आप ग्राउंड फ्लोर पे रहते हैं, फर्स्ट पे, सेकंड पे? फर्स्ट फ्लोर पे। अस्तु, भवती प्रथमे तले वसति, प्रथमे तले वसति। अधुना किम् अस्ति? उपहास कृते वदामि। यथा भवती अस्ति और कोऽपि गृहे लघु बालः भवति, सः किं करोति? एक सार्धं सोपानद्वयं सोपानत्रयम् अपि आरोहणं करोति, दो दो तीन तीन सीढ़ियां एक साथ चढ़ जाता है, समस्या नास्ति। परंतु भवितुं शक्नोति, गिर सकता है। यदि एकम एकम सोपानस्य आरोहणं कुर्मः चेत् सरलतया सम्यक् प्रकारेण गच्छामः। तो सरल से कठिन की तरफ चलेंगे ना तो समस्या न भविष्यति। सरलतः कठिनं प्रति। तो सरलम किम् अस्ति? भवन्तः बेसिक स्तरे, आरंभिक स्तरे किं किं पठितवन्तः? आपने आरंभिक स्तर पे क्या क्या पढ़ा? सः पठति, कः पठति, एषः पठति, बालकः पठति, छात्रः पठति, युवकः पठति, बालिका पठति, अध्यापिका पाठयति अथवा पठति, शिक्षकः पठति, जनकः पठति, पुत्रः पठति। एतत् सरलं भवति। एतेषां बहुवचनमस्ति। सः पठति, ते पठन्ति, एषः पठति, एते पठन्ति, कः पठति, के पठन्ति। पुल्लिंग समाप्तं, स्त्रीलिंगं। सा पठति, एषा पठति, का पठति, सा पठति, ताः पठन्ति, एषा पठति, एताः पठन्ति, का पठति, काः पठन्ति, बालिका पठति, बालिकाः पठन्ति, छात्रा पठति, छात्राः पठन्ति, महिला पठति, महिलाः पठन्ति, गायिका पठति, गायिकाः पठन्ति। उत्तमा भवति, महिला उत्तमा भवति, अच्छी महिला, उत्तम महिला। उत्तमा पठति, उत्तमाः पठन्ति। निपुणा अपि भवति, निपुणा पठति, निपुणाः पठन्ति। श्रेष्ठ भी होते हैं ना, श्रेष्ठा भवति, क्षम्यतां, श्रेष्ठा पठति, श्रेष्ठाः पठन्ति। सम्यक् अस्ति? एवं यदि वदति चेत मेरे लिए तो समस्या नहीं होगी, आप कहीं से भी बोल दो, परंतु भवती स्वयमेव कंफ्यूजन भविष्यति। एक वाक्यं कठिनं प्रयोगं करोति, एक वाक्यं सरलं प्रयोगं करोति चेत् कंफ्यूजन भवति। तो सरलतः कठिनं प्रति यदि चलति
चेत् सम्यक् अवगमनं भवति। तो आपको एकदम से सही में समझ में आएगा, और जो सुनने वाले हैं तेषां कृते अपि सरलता भवति। हाँ, समझ में आ रहा है। एक बार बिजली का झटका है, तेज बल्ब जले, फिर धीरे, फिर तेज, फिर धीरे, फिर तेज, फिर धीरे, लास्ट में क्या होता है, वो इंस्ट्रूमेंट फ्यूज हो जाएगा। वो इंस्ट्रूमेंट जल जाएगा। अतः अधुना वदतु, अधुना वदतु। सः पठति, ते पठन्ति। कः पठति? सः बालकः पठति। सा वदति, का वदति, सा वदति। काः वदन्ति, ताः वदन्ति। बालकः क्रीडति, बालकाः क्रीडन्ति। बालिका पिबति, बालिकाः पिबन्ति। सम्यक् महोदय, महोदय? हाँ, सम्यक् सम्यक्, उत्तमम् उत्तमम् उत्तमम्। अत्र अस्ति, अहं नाम वदामि, शिल्पा पटेल जी, नमस्ते जी। नमस्ते। अच्छा, शिल्पा पटेल द्वयम् अस्ति वा? जी, वाक्यानि वदति वा? आम्। जी, वदतु कृपया। बालिका पठति, बालिकाः पठन्ति। महिला शाटिकां धरति, महिलाः शाटिकाः धरन्ति। बालकः क्रीडति, बालकाः क्रीडन्ति। सा पिबति, ताः पिबन्ति। सम्यक्? हाँ, सम्यक् अस्ति। शिल्पा अस्ति तर्हि कथं सम्यक् भवितुं शक्नोति? सम्यक् अस्ति, उत्तमम् अस्ति। इतोपि वदतु। महिला गायति, महिलाः गायन्ति। बालिका नृत्यति, बालिकाः नृत्यन्ति। काकः उडति, उडति, काकाः उडन्ति। काकः डयते, खलु? काकः डयते, काकाः डयन्ति। डयन्ते। परस्मैपदी। छात्रः पठति, छात्राः पठन्ति। जी, सर्वनाम पदानां प्रयोगं कृत्वा अपि वदतु कृपया। सः लिखति, ते लिखन्ति। खलु? सम्यक्? उत्तमम् उत्तमं। भवती कुत्र वसति? सूरत नगरे। ओहो, सर्वे गुजराती जनाः मया सार्धं बहु सम्यक् प्रकारेण पठन्ति। उत्तमं। कुत्रचित् हीरा व्यापारी, गुजरपदस्य बहवः जनाः अत्र कुत्रचित् हीरा अस्ति, कुत्रचित् वस्त्रव्यापारम् अस्ति, कुत्रचित् ढोकला अस्ति, उत्तमं, कुत्रचित् किम् अस्ति, वो भुजिया अस्ति, उत्तमम्। अभी तो दिवाली घारी च अस्ति। घारी न जानामि, यदा अहं भवतः पार्श्वे आगमिष्यामि तदा घारी यदा दास्यति तदा जास्यामि। ढोकला अत्र वयं यदा कदा आनयामः, यदा कदा। घारी किं भवति इति न जानामि। जलेबी स्वादिष्ट अस्ति। निश्चयेन निश्चयेन। जी जी जी, उत्तमं। जलेबी स्वादिष्ट अस्ति। जी जी, नूतन जी भवान वदतु कृपया। बालकः खादति, बालकाः खादन्ति। एष बालकः खादति, एते बालकाः खादन्ति। खादति, साः खादन्ति। एषः खादति, एषः खादति।
हाँ पुनः वदतु, खादन्ति पुनः वदतु। एषा, एषाः एषः न भवति, एषा एकवचनं। एषा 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 खादति, एताः खादन्ति। उत्तमं। नूतनः वदति, नूतना अपि वदिष्यति। मातरमपि ददातु। भार्या अस्ति समीपे? समीपे भार्या, या No, no, no. Yeah. आम, Yes, आम, yeah. आम। आम। तो पुष्पा। नूतन साह वदति, नूतना साह अपि वदिष्यति। आपने बोला वो भी बोलेंगी। Oh my God. Say it now. It's your turn. जी नमस्ते, जी नमस्ते। नमस्ते। बालक पठति, बालकाः पठन्ति, छात्रा पठति, छात्राः पठन्ति, पठन्ति, गायका गायति, गायकाः गायन्ति। उत्तमम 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 उत्तमम। तो मित्राणि, अष्टवादनं जातं। लता जी वक्तुम् इच्छति वा? आम्, भवान् न पृच्छति चेत् अहं निद्रां करोमि। ओहो, किं करोमि, मम अपि सीमा अस्ति। अत्र नूतनजनानां संख्या अधिका अस्ति। अहं चिन्तितवान् भवन्तः सर्वे पुरातनाः, अतः नूतनानां कृते अधिक अवसरं ददामि। कारणं ते नूतनाः सन्ति, भवन्तः तु पूर्वं भवन्तः सर्वे पठितवन्तः, अतः नूतनानां कृते अधिक अवसरः है। तो भवती पुरातनी अस्ति, एतस्य अभिप्रायः एवं नास्ति कि अहं न दास्यामि, अहं ददामि। वदतु भवती। किन्तु अहं पण्डिता नास्ति। नहीं, वदतु वदतु। वो अहं स्वयमेव निर्णयं कृतवान् यत् यत् नूतनाः सन्ति तेषां कृते अधिक अवसरः है। अन्यथा ते पलायनं करिष्यन्ति। अरे ये तो पता नहीं कहाँ से आ रहे हैं, हमारे वाले तो है ही नहीं, पता नहीं कौन है ही नहीं, इनको मौका दे रहे हैं। अतः नूतनानां कृते अधिक अवसरः है। सही सही। जी जी वदतु। सः पठति, कः पठति, पुरुषः पठति, एषः पठति, पुरुषः पठति, पुरुषाः पठन्ति, सः पठति, ते पठन्ति, कः पठति, के पठन्ति, एषः पठति, एते पठन्ति, एषा पठति, एताः पठन्ति। सम्यक्। उत्तमम् उत्तमम्। अधुना अहं वदामि, भवन्तः पश्यन्तु, शृण्वन्तु, कुर्वन्तु। अब मैं बोलता हूँ, आप देखें और करें। अत्र नूतन महोदयेन सार्धं, नूतन महोदयस्य भार्या अस्ति। नूतन महोदय कदापि न क्रीडति, कभी भी नहीं खेलते। तो आज हम खिलाएंगे उनको, नूतन जी को भी खिलाएंगे, माता जी को भी खिलाएंगे, और बैठे बैठे खिलाएंगे, ज्यादा दुड़वा के नहीं खिलाएंगे। अस्तु तर्हि ये पुरातनः सन्ति ते जानन्ति, जो पुराने वो जानते। ये नूतनः सन्ति, तेषां कृते क्रीडा अस्ति। आकाश भूमि पातालम्। आकाशः भूमिः पातालम्। आकाशः कुत्र भव, यदा वयम् आकाशं वदामः, अरे वो वीडियो ऑन नास्ति, यदा वयम् आकाशं वदामः तदा किं चिन्तयामः? आकाशः उपरि अस्ति, भूमिः यस्य उपरि वयं, पातालं यदा वयं वदामः अधः अस्ति। तर्हि तथैव अभिनयं करिष्यामः, वैसे ही अभिनय करेंगे। सर्वे वीडियो ऑन कुर्वन्तु, सभी वीडियो ऑन करें, तदा एव क्रीडा भविष्यति, अन्यथा क्रीडा न भविष्यति। अत्र ख्वाहिश राजपुर एक लघ्वी बालिका अस्ति। ख्वाहिश जी नमस्ते, वदति वा? बोलेंगे? वाक्यानि वदति? नृत्य करो जी ख्वाहिश जी बोले। मनी करो तो ख्वाहिश जी ध्वनि न आगच्छति, ध्वनि आवाज न आगच्छति। उच्चै वदतु, जोर से। न आगच्छति, जोर से वदतु, उच्चै। अस्तु तर्हि न आगच्छति, चिन्ता नास्ति, खेलामः, खेलते। आकाशः
पूर्णं कुर्वन्तु। आकाशः, भूमि, पातालम्, आकाशः, भूमि, पातालम्, पातालं, भूमि, आकाशः, भूमि, पातालम्। अवगतवन्तः? सर्वे अवगतवन्तः? तो एवमेव वयं खेलामः। आकाशः, भूमि, पातालं, भूमि, आकाशः, भूमि, आकाशः, भूमि, आकाशः, भूमि, पातालं, भूमि, पातालं। बहूनां जनानां पातालम् उपरि अस्ति। न न न न भविष्यति। अवगतवन्तः? यदा अहम् आकाशः वदामि उपरि कुर्वन्तु, भूमि वदामि मध्ये कुर्वन्तु, पातालं वदामि अधः कुर्वन्तु। अस्तु, अधुना क्रीडायाः आरम्भः भवति। अब तक तो ट्रायल था, ट्रायल वर्जन देते हैं ना 30 दिन के लिए। अधुना ट्रायल वर्जन समाप्तं जातम्, अधुना पेड वर्जन आगच्छति। तो यह त्रुटि करोति सः क्रीडातः बहिः भवति, यह त्रुटि न करोति सः विजेता भवति अथवा सा विजेत्री भवति। ठीक है? आकाशः, भूमि, पातालं, भूमि, आकाशः, भूमि, पातालं, भूमि, पातालं, भूमि, पातालं, भूमि, आकाशः, भूमि, आकाशः, भूमि, पातालं, भूमि, आकाशः, भूमि, पातालं। डॉक्टर सरोज जी, पाताल उपरि अस्ति। नहीं न न महोदय, आकाशः अस्ति। अहं पातालम् उक्तवान्, भवती पूर्णरूपेण पातालं तत्रैव अस्ति। तो मित्राणि, चलामः, श्वः पुनर्मिलामः। एकवारं इतोपि किञ्चित् वक्तुम् इच्छामि। अद्य वयं प्रथमा विभक्ति विषये पठितवन्तः, श्वः वयं द्वितीया विभक्ति विषये पठिष्यामः। आज हमने प्रथमा विभक्ति के विषय में पढ़ा, उन्हीं के कर्तृपदों का प्रयोग किया। अधिकाधिकम कथम एकवचन बहुवचन, सह पठति, ते पठन्ति, कः पठति, के पठन्ति, एषः पठति, एते पठन्ति, पुरुषः पठति, पुरुषाः पठन्ति, जनकः पठति, जनकाः पठन्ति, गायकः पठति, गायिकाः पठन्ति, नायिका पठति, नायिकाः पठन्ति, उत्तमः पठति, उत्तमाः पठन्ति, निपुणः पठति, निपुणाः पठन्ति, श्रेष्ठः पठति, श्रेष्ठाः पठन्ति, धनिकः गच्छति, धनिकाः गच्छन्ति, निर्धनः गच्छति, निर्धनाः गच्छन्ति, उत्तमः गच्छति, उत्तमः गच्छन्ति, निपुणः गच्छति, निपुणाः गच्छन्ति, सैनिकः गच्छति, सैनिकाः गच्छन्ति। सैनिकः गच्छति तदा एवं करोमि अर्थात एकवचनमस्ति, सैनिकाः गच्छन्ति तदा एवं करोमि अर्थात बहुवचनमस्ति। अवगतवन्तः? आम् आम्। सा गच्छति, का गच्छति, काः, एषा गच्छति, सा गच्छति, ताः गच्छन्ति, एषा गच्छति, एताः गच्छन्ति, का गच्छति, काः गच्छन्ति, महिला गच्छति, महिलाः गच्छन्ति, देशभक्ता गच्छति, देशभक्ताः गच्छन्ति, जननी गच्छति, जनन्यः गच्छन्ति, जनन्यः गच्छन्ति। उत्तमम्। इतोपि अस्ति, इतोपि किम् अस्ति, यथा वयम् अहम्, अहं स्वस्य कृते अहं, मैं, इसका प्रयोग करते हैं। अत्रापि प्रथमा विभक्ति एव भवति, यहाँ पर भी प्रथमा विभक्ति ही होती है। अहम, परंतु पुरुष परिवर्तनम भवति, पुरुष का परिवर्तन होता है। अहम गच्छामि, अहम पठामि, अहम लिखामि, अहम खादामि, अहम शृणोमि, अहम वदामि, अहम पश्यामि, अहम पठामि, अहम पाठयामि, अहम गच्छामि, अहम आगच्छामि, अहम उत्तिष्ठामि, अहम उपविशामि, अहम धावामि, अहम पतामि, एवं अहम चलामि, अहम लिखामि। एतस्य बहुवचनम् अहम पठामि, वयं पठामः, अहम लिखामि, वयं लिखामः, अहम खादामि, वयं खादामः, अहम शृणोमि, वयं शृणुमः, अहम वदामि, वयं वदामः, अहम पश्यामि, वयं पश्यामः। अत्रापि प्रथमा विभक्ति एव अस्ति, परन्तु पुरुष परिवर्तनं भवति। अत्र उत्तमः पुरुषः अस्ति, तत्र प्रथमः पुरुषः आसीत्,
अत्र उत्तमः पुरुषः अस्ति, परन्तु विभक्ति प्रथमा एव अस्ति, एतत् अवधातव्यम् अस्ति। चंचल मिश्रा जी अवगतवान्? आं महोदय। समझ में आगतवान्? आं महोदय, आं। सरलम् अस्ति? आगतवान्। सरलम् अस्ति? जी महोदय। आं महोदय। सरसम् अस्ति? मधुरम् अस्ति? मधुरमपि अस्ति? जी। हाँ, तो शुगर टेस्ट करो, शुगर टेस्ट कारयतु। मधुरम अस्ति ना, सरसम अपि अस्ति, सरलम अपि अस्ति, मधुरम अपि अस्ति, तो शुगर होने की संभावना है, क्योंकि अधुना दीपावली अस्ति अतः मधुरम अपि अधिकम खादति मधुरम शृणोति। तो अधिकता न हो जाए, ठीक है। तो बहुत अच्छा। अस्माकं कक्षा मध्ये मित्रतावत् वयं पाठयामः, पठामः, पढ़ाते हैं, पढ़ते हैं। तो रमेश जी ने आज कुछ बोला नहीं, उनका भी कुछ आशीर्वचनांसि स्वीकुर्मः। रमेश जी किमपि वक्तुम् इच्छति वा? रमेश दुबे जी। एतत् सम्यक् कक्षा भवति। 5-7 वाक्य भवान् अपि वदतु। अन्यथा कहोगे अहं ज्येष्ठतमः अस्मि, ज्येष्ठतमः अहम् अस्मि, एकमपि वाक्यस्य कृते अवसरं न ददाति भवान्। जी जी, अस्तु अस्तु। जी जी। छात्रा क्रीडति, कः क्रीडति? छात्रा क्रीडति, बालकः क्रीडति, शिष्यः क्रीडति, पुत्रः क्रीडति, सा क्रीडति, बालिका क्रीडति, छात्रा क्रीडति, का क्रीडति, एषः क्रीडति, एताः क्रीडन्ति, एताः क्रीडन्ति, एताः क्रीडन्ति, लता क्रीडति, छात्राः क्रीडन्ति। उत्तमम्, उत्तमम्, उत्तमम्। इसमें प्रथमा विभक्ति में कोई उपपद विभक्ति भी होती है, जैसे द्वितीया के लिए तृतीया वगैरह में होती है, तो ऐसा प्रथमा कर्ता के संदर्भ में कोई ऐसा तो नियम नहीं हो, तो वहां तो कर्ता तो मूल रूप से प्रथमा तत्र कर्मणि प्रयोगे वयं कर्म पदस्य प्रथमा विभक्ति प्रयोगं कुर्मः। वहां पर भी प्रथमा का थोड़ा ध्यान रहता है ना। वयं अधुना एव कर्मवाच्यं पठितवन्तः। यदा कर्मवाच्यं वयं वदामः तदा कर्मपदस्य प्रथमा भवति। एक तो विशेष स्थिति ये रहती है। नाम पद के लिए है, और संबोधने अपि प्रथमा सदृशम एव भवति। संबोधन में भी प्रथमा जैसा ही होता है। यथा हे राम, हे लक्ष्मण, हे सीते, संबोधनम भवति, प्रथमा समानमेव भवति। एक वचने किंचित परिवर्तनं भवति, अन्यथा तो तथैव भवति। यथा हे बालक, हे बालकौ, हे बालकाः, तो प्रथमा संबोधनम समानमेव भवति। और इतोपि विशिष्टं न महोदय, उपपद विभक्ति नास्ति। न भवति। प्रथमा विभक्ति, हाँ, उपपद विभक्ति नास्ति। प्रथमा तो प्रथमा एव अस्ति। और को आरे की जरूरत है ना, पहला तो पहला ही है। प्रथमा कर्ता अस्ति, आम्, एकवचनी बहुवचनी विभक्ति नास्ति। नास्ति, हाँ। सम्यक् सम्यक्। एतत् नूतनः। अस्तु, तर्हि एकां हास्यकणिकां श्रावयित्वा विरमामि। एक हास्यकणिका सुना करके, चुटकुला सुना करके विराम लेते हैं। एकवारं लोकयाने, लोकयानं सर्वे जानन्ति, बस लोकयाने आसन्दस्य उपरि एकः यात्रिकः उपविष्टः भवति, बैठा हुआ होता है। द्वितीय यात्रिकः आगच्छति, सः अपि उपविशति। द्वितीय यात्रिकः अपि उपविशति। द्वितीय यात्रिकः आगच्छति, उपविशति। एक निमेष पश्चात, 1 मिनट पश्चात सः प्रथमं यात्रिकम् एवं पश्यति, एवं पश्चात वदति, कथयति, कथयति, भवान् जापान देशीयः? तदा प्रथमः यात्रिकः वदति, न, अहं जापान देशीयः न। द्वितीय यात्रिकः एवं मुख परिवर्तनं कृत्वा एवं उपविशति। पश्चात
द्विनिमेष पश्चात 2 मिनट पश्चात सः पुनः पृच्छति भवान् जापान देशीयः? तदा प्रथमः वदति न न अहं जापान देशीयः न। पुनः द्वितीय यात्रिकः एवं उपविशति। द्विनिमेष पश्चात 2 मिनट पश्चात सः भ्राता भो भ्राता भवान् जापान देशीयः? यदा तृतीयवारं सः पृच्छति तदा प्रथमः यात्रिकः किञ्चित् क्रोधितः भवति। आम् अहं जापान देशीयः। तदा द्वितीय यात्रिकः वदति परंतु भवान् जापान देशीयः न प्रतिभाति। आप जापानी नहीं लग रहे हैं। शांति मंत्रम वदामः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्ति मा कश्चित् कश्चित् भवेत्। ओम शांति शांति शांति। नमः। सभी को सादर नमस्ते। नमो नमः। नमो नमः। वक्तुमिच्छति प्रष्टुमिच्छति चेत् वदतु पृच्छतु। नमो नमः। धन्यवाद महोदय। श्वः पुनर्मिलामः। नमो नमः। शुभरात्रि महोदय। शुभरात्रि शुभरात्रि। धन्यवाद महोदय। नमो नमः। स्वागतम। नमो नमः। स्वागतम। धन्यवाद स्वागतम। शुभरात्रि महोदय। महोदय शुभरात्रि। शुभरात्रि जी राजेश्वरी जी। ये जो क्लास होगी कब तक होगी? 13th 14th को भी होगी महोदय? एकवारं मुख दर्शनं कारयतु यावत् पर्यन्तं भवती वदिष्यति तावत् पर्यन्तं भविष्यति। भवती वीडियो किमर्थम् ऑन न करोति? नमस्कारं महोदय। नमस्ते महोदय जी। यावत् भवती इच्छति तावत् भविष्यति। भवताम् आदेशः शिरोधारी अस्ति। भवताम् आदेशः यावत् पर्यन्तं भविष्यति तावत् पर्यन्तं कक्षा चलिष्यति, चिन्ता नास्ति। नाम भिन्न भविष्यति। लेवल 1, लेवल 2, लेवल 3, लेवल 4, लेवल 5 एवं नाम भिन्न भविष्यति। कक्षा यथा भवताम् इच्छा भवति। महोदय अस्तु राजेश्वरी जी। महोदय पेपर भी होगा। राजेश्वरी जी कुत्र वसति भवती? अहं गुरुग्रामनगरे वसति। ओहो भवती तु समीपस्था एव अस्ति। राजेश्वरी दक्षिण भारतीय अस्ति? आम् अहम् आन्ध्रराज्ये। अत्र भारतस्य विशेषता अस्ति। मुखद्वारा न नामद्वारा अपि ज्ञानं भवति एतस्य स्थानस्य अस्ति एषः अथवा एषा। वेंकटेश जी भवान् अपि आन्ध्रप्रदेशीय अस्ति वा? नहीं बेंगलुरु नगरे वसति। मूलरूपेण कन्नड अस्ति? कर्नाटकता एव अस्ति? उत्तमं। किं करोति राजेश्वरी जी भवती? किं कार्यं करोति? अहं शिक्षिका अस्मि। अहं शिक्षिका अस्मि। विषयः? सोशल साइंसेस। सामाजिक विज्ञान शिक्षिका अस्ति। कस्मिन् विद्यालये पाठयति? हेरिटेज शिक्षिका अस्ति। उत्तमं। गुरुग्राम नगरे अस्ति खलु? निजी विद्यालय अस्ति। बहु प्रसिद्धः विद्यालयः अस्ति। हाँ प्रसिद्धः विद्यालयः अस्ति। बहु धनं स्वीकुर्वन्ति? न ज्ञानं ज्ञानं। फीस ओके फी इज ओके। एवं अहं चिन्तितवान् बहुत महंगा स्कूल है एवं जना वदन्ति। विद्यालय विषये वदन्ति बहु उत्तमः विद्यालयः अस्ति। उत्तमः विद्यालयः, सम्यक् विद्यालयः, बहु उत्तमः विद्यालयः अस्ति। और संपूर्ण भारतात् इतोपि विदेशात् अपि छात्राः तत्र आगच्छन्ति एवम् अस्ति वा? हाँ इंटरनेशनल प्रोग्राम अस्ति। जी जी भारतीय अस्ति। उत्तमम् उत्तमम्। हाँ तो आपने क्या पूछा? भवती किम ज्ञातुम् इच्छति? क्या जानना चाहते हैं आप? मैं जानना चाह रही थी कि ये जो क्लास है 7 दिन के होते हैं तो 13th 14th को भी होंगे क्या? अस्तु दीपावली कारणेन पृच्छति। हाँ
दीपावली कारणे प्रयासं करिष्यामि। यदि अतिव्यस्तता भविष्यति चेत् तु समस्या अस्ति। यदि अतिव्यस्तता न भविष्यति चेत् यथा भवत्याः कृते अपि दीपावली पर्व अस्ति, मम कृते सर्वेषां कृते अस्ति, सर्वेषां सहभागिता सहमति भविष्यति चेत् कुर्मः, अन्यथा अग्रे अपि चलिष्यति, चिन्ता नास्ति। 2 दिन वहाँ रोक देंगे तो 2 दिन अग्रे चलिष्यामः। भवत्याः इच्छा अस्ति, भवती वदतु, भवती किं कर्तुम् इच्छति? हॉलिडे अवकाशम् इच्छति भवती? हाँ, चिंता नास्ति, अवकाशं कुर्मः तर्हि। थैंक महोदय, यू, धन्यवाद। पेपर जी महोदय, चंचल जी। अध्ययन के बाद परीक्षा भी होगी। परीक्षा अधुना एव चलति, पश्यतु महोदय शिक्षिका अस्ति, महोदय मया सार्धं संस्कृत सम्भाषणं करोति, एषा परीक्षा एव अस्ति। जी, एषा परीक्षा एव अस्ति। लिखित परीक्षा अपि भवति, तत्र तस्य कृते भिन्न व्यवस्था अस्ति। पत्राचार द्वारा संस्कृत, तत्र लिखित परीक्षा भवति, अत्रापि भवति, परन्तु अत्र तथा नास्ति। अधुना भवान् परीक्षा विषये पृच्छति, पश्चात् भवान् प्रमाणपत्र विषये प्रश्नं करिष्यति, अतः वदामि कि अत्र परीक्षा भवति, परन्तु प्रमाणपत्र वाली न भवति। प्रमाणपत्र वाली यदि इच्छति चेत् पत्राचार द्वारा संस्कृतं 300 रुपया शुल्क अस्ति, 300 शुल्कम् अस्ति, मासे 2 वारं चलति पत्राचार द्वारा संस्कृतं। तत्र भवान् यदि लिखति चेत् प्रमाणपत्रमपि प्राप्नोति। आम् महोदय। कुतः अस्ति चंचल जी? मध्य प्रदेश राज्यस्य। जी जी जी, भवान् तु हृदय प्रदेशात् अस्ति, उत्तमम्। मध्य प्रदेश अर्थात